शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं
न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो
न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो
शिवशक्त्यायुक्तो यदि भवति शिवशक्त्या युक्तो न चेदेवं देवो प्रभवितुं न चेदेवं देवो अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि हरिहरविरिच्चादिभिरपि प्रणतो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कदमकृतपुण्यः प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो
न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणुन्तो स्तोतुं वा
कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति।
शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति।
शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शिवशक्त्या युक्तो न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतः पुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः
प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिच्चादिभिरपि प्रणन्तो स्तोतुं वा कथमकृतपुण्यः प्रभवति।